प्राच्यां रक्षप्रदीच्यां जजण्डिके रक्षरक्षणे ब्राह्मणेनात्मसोमश्चोत्तरस्यां तदेश्वरी मध्यमाभ्यां नमः सौर्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चाप्यन्तघोराट्तैरक्षास्मां तदा भवं कवचायुं खड्गयों अनामिकाभ्यां नमः खड्गशूलकदादीनि यानि चास्मानि देविके करवल्लभलङ्केकतैरस्मान् नक्षतर्वतः करिष्ठिकाभ्यां नमः सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्रायणो देवी दुर्गे देवी नमोऽस्तुते करतलकर्मष्टाभ्यां नमः खड्गिनी शूलिनी घोरागजनी चित्रिणी तथा शङ्खिनी चापनी मानवशक्ति परिकारिता हृदयाय नमः पायिनो देवी पायखड्गेन जाम्बिके खण्डास्तनिर्नप्पादितापद्यानि स्वरेण च शिरसे स्वाहा प्राच्यां रक्षप्रदीच्यां चण्डिके रक्षदक्षिणे ब्राह्मणेनात्मसोमश्चोत्तरस्यां तदेश्वरी शिखायै वषडो सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यन्तघोराट्तै रक्षास्मां तदा भवं कवचायुं खड्गशूलकदादीनि यानि चास्त्राणि देविके करवल्लभलङ्केकतैरस्मां नक्षतर्वतः नेत्रत्रयाय भूषणो सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्रायणो देवी दुर्गे देवी नमोऽस्तुते हस्त्राय भटो भूर्भुवस्सवरोपरिदिग्बन्धः ध्यानं खड्गं चक्रगदेषु चापमरिकां शूलं भुजुण्डीं शिरः शङ्खं सन्तततीं करैस्तनयनां सर्वाङ्गभूषां नीलास्पत्युतिमास्यपाददशकां सेवे महाकालिकां यामस्तोत्स्वमिते हरौ कमलजो हन्तुं मधुं कैटवम् अक्षस्रक्परशूलदेशु पुरुषं पद्मं धनपुण्डिकां दण्डं शक्यमसिञ्च जन्मजलदं घण्टां सुराभाजनं शूलं वाशसुदर्शने तदतीं हस्ते प्रवालप्रभां सेवे सेरिपमर्थिनीयमहालक्ष्मीं सरोजस्थिरां घण्टाशूलहवानि शङ्खमसले चक्रं धनस्सायकं हस्ताब्दे गर्वे गणानगरसंस्थितां चतुर्यप्रभां गौरी देह समुद्भवां त्रिजगदां आधारभूतां महापूर्वामत्र सरस्वती मनुमते शुद्धादिदैत्यादिनी नमृथ्वी तत्त्वात्मिकायै चण्डी परमेश्वरी देव्यै नमः गन्धं परिकल्पयामि नमः धूपं परिकल्पयामि नमः रं तेजस्तत्त्वात्मिकायै दीपं परिकल्पयामि नमः रं तेजस्तत्त्वात्मिकायै दीपं परिकल्पयामि नमः अमृतत्वात्मिकायै अमृतनिवेदनं परिकल्पयामि संसर्वतत्त्वात्मिकायै ताम्बूलादि सकलोपचारपूजां परिकल्पयामि गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुदेवो महेश्वरः गुरुसाक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः अस्य श्री सप्तशती प्रथमचरित्रस्य ब्रह्मा ऋषिः गायत्री छन्दः श्रीमहाकाली देवता रक्तदन्तिका बीजं नन्दाशक्तिः अग्निस्तत्त्वं ऋग्वेदस्वरूपं श्रीमहाकाली प्रीत्यर्थे जपे विनियोगः ध्यानं खड्गं चक्रगदेशजापमलिकां शूलं भुजुण्डीं शिरः शङ्खं सप्तदलीं गणेशनयनां सर्वाङ्गभूतां नीलास्पत्युतिमास्य पाददशकां यामस्तोत्स्वपिते हरो कमलजो हन्तुं मधुं कैटवम् ॐ नमश्चण्डिकायै ॐ ऐं मार्कण्डेयपवाच सावर्णिस्सूर्यतनयो यो मनः कथ्यतेष्टमः नियामयोत्पत्तिं विस्तरात् कथतो महामायानुभावेन यथा मन्वन्तराधिपः सपभूप महाभागस्सावर्णिस्सरयोरवेः स्वारोचिषेन्तरे पूर्वं चैत्रवंशसमुद्भवः सुरथो नाम राजा भूत्समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजाः पुत्राणि बहुरसां बभूव शत्रवो भूपाः कोला विघ्नन्तिनस्तदा तस्य धैर्यविरुद्धप्रबलदण्डिनः न्यूनेरपसतेर्युद्धे कोला ततः स्वपुरमाया ज्योतिषदेतादिवो भवतु आक्रान्तः स महाभागस्तैस्तदा प्रवरालिभिः ततो मृगया व्याजेन भृतस्वाम्यः स भूपतिः एकाकी हयमारुह्य जगामगहनं वनम्
हस्तो किञ्चित् सकालं च मुनिना तेन सत्कृतः यतस्ते तस्य वितरं तस्मिन्मुनिवनाश्रमे मद्वर्जैस्तेन सद्वर्गे धर्मतः पाल्यते न वा न जाने सप्रधानो मे शूरहस्ते सदा मदः अनुवर्त्यं ध्रुवन्ते च कुर्वन्यन्यमहीभृतां असम्यग्वयशीलैस्ते कुर्वन्त्यः सततं जयम् तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्शतः समृष्टस्तेन कस्तम्भो हेतुश्चागमनेत्रकः प्रत्युवाच सतं वैश्य प्रश्रयामनतोऽन्द्रुवं समाधिर्नाम वैश्योऽहमुत्पन्नो धनिनाङ्गुरे वनमभ्यागतो दुःखे निरस्यश्चाप्तबन्धुभिः सोऽहं न वेद्य पुत्राणां कुशलात्मिकाम् कथन्ते किन्न सद्वृत्ता दुर्वृत्ता किन्नु मे स्तुताः यैर्निरस्तो भवान् लुब्धैः पुत्रदारादिव्यर्थनैः वैश्यमुवाच किं करोमि न बध्नात् मम निष्ठुरतां मनः येष्यन्यज्ञपि तस्तेऽहं नरलब्धे निराकृतः यत्प्रेम प्रवणं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्यञ्च जायते मार्कण्डेय उवाच समाधिर्नाम वैश्योचो सतपार्थिवसत्तमः कृत्वा ततो यथा न्यायं यथार्हं तेन संविदम् राजोवाच दुःखाय जन्मे मनसः स्वचित्तायत्ततां विना मम त्वङ्गजराज्यस्य राज्याङ्गेष्वखिलेष्वपि स्वजनेन च सन्त्यक्तते शुहार्ति तथाप्यदि एवमेष तथाहञ्च तावप्यत्यन्त दुःखितौ ममास्य च भवज्येषा विवेकान्धस्य मूढता ज्ञानमस्य समस्यस्य चन्तोर्विषयगोचरे केचिद्यवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिजो मनजास्पत्यं किन्नुते न हि केवलम् मनुष्याणां च यन्तेषां तुल्यमन्यत्ततो भयोः ज्ञाने विसजमस्केतान् पतङ्गान् चावजञ्जुषु लोभात् प्रत्युपकाराय नन्वेतां किन्न पश्यसि तथा विभवता वर्ते मोहगर्ते निपातिता महामाया हरेस्ते यत्तया सम्मोक्ष्यते जगतो ज्ञानिनामविजेतांसि देवी भगवती हि सा सैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तेर्हेतुभूता सनातनी राजोवाच प्रवीतिगतमुत्पन्ना सा कर्मास्यास्य किन्विजा यत्स्वभावा च सा देवी यत्स्वरूपा यदुद्भवा ऋषिरुवाच तथापि तत्समर्पत्यर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थमाविर्भवति सा यदा आर्ये आस्तीर्यशेषमवजत्कल्पान्ते भगवान् प्रभुः तदात्तावसरो घोरो विख्यातो मधुकैटभो दृष्ट्वा तावसरो जोग्रो प्रसप्तं च जनार्दनौ तुष्टावयोगनिद्रान्तामेकाग्रहृदयस्थितः निद्रां भगवतीं विष्णोदतुलां तेजसप्रभुः
त्वं स्वाहा त्वं स्वधा त्वं ह्यव षट्कारस्वरात्मिका त्वमेव सन्ध्या सावित्री त्वं वेद जननी परा त्वयेतद्धार्यते विश्वं तयेतत्सृज्यते जगतो तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा शङ्खनी चापनी बाणभुषण्डी परिगायुधा सौम्या सौम्यधराशेष सौम्येभ्यः स्वतिसुन्दरी तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे मया यया त्वया जगत्स्रष्टा जगत्पात्वित्यो जगतो कालिदास्ते यतो तस्त्वां कस्तोतुं शक्यमान् भवेत् सा त्वमित्थं प्रभावैः स्वेरुदारे देव संस्तुता बोधस्थक्रीतामस्य हन्तुमेतो महासुरौ एवं स्तुता तदा देवी तामसी तत्र वेधसा निर्गम्य दर्शने तस्थो ब्रह्मणो व्यक्तजन्मनः उत्तस्थो जगन्नाथस्तया मुक्तो जनार्दनः क्रोधरक्ते क्षणावत्तं ब्रह्माणं जनितोद्यमो समुत्थाय ततस्ताभ्यानुजते भगवान् हरिः उक्तवन्तो वरोस्पत्तो व्रयितामिति केशवम् भवेतामद्य मे तुष्टोमो मध्याववावपि ऋषिरुवाच विलोक्यताभ्यां गजितो भगवान् कमलेक्षणः आवाञ्जहिन यत्रोर्वीसरिरेण बलिप्लुता तथेत्युक्ता भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छन्ये जगनीशरसीतयोः हेलो देवासनमभर्जद्धं पूर्णमब्धशतं पुरा महिषेश्वराणामधिपे देवानां च पुरन्दरे ततः पराजिता देवा पद्मयोनिं प्रजापतिं पुरस्कृत्य गदास्तत्र यत्रेष गरुडध्वजौ सूर्येन्द्राग्निलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारां सस्वयमेवाधितिष्ठति एतत्त्वकटदं सर्वमवरादि विचेष्टदं शरणं च प्रसन्ना स्ववतस्य विचिन्त्यताम् ततोऽधिकोपपूर्णस्य शक्यनोपतनात्ततः निश्चक्राव महत्तेजो ब्रह्मणः शङ्करस्य च अतीवते च चक्कोटं ज्वलन्तमिव पर्वतं तदुषस्ते सुरास्सत्रज्वाला व्याप्तदिगन्तरम् यतभोच्छां भवन्ते च स्थेना जायत तन्मुखं यां येन च भवन् केशा बाहवो विष्णुतेजसा ब्रह्मणस्थे तदापादौ तदङ्गुल्योर्कतेजसा वसूनाञ्जकराङ्गुल्यः कौबेरेण च नासिका
ध्रुवोच संजयोस्तेज श्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा शूलं शूलादिनिष्कृष्क ततो तस्यै पिनाकधृग चक्रदत्तवान् कुच्यस्तपट्पाच्य स्वचक्रतः वज्रविन्दस्तपट्पाच्य कुशलादपराधिपः ततो तस्येदहस्राक्षो मैरावै दादो समस्तरोमगोपेशरश्मेन्दिवाकरः कालस्य दत्तवान् खड्गं तस्कै चर्म चरन्मलम् अर्धचन्द्रं तथा दिव्यं केयूरान् सर्वबाहुषो नोपरो विबलो तद्वज्रे एकमनुत्तमम् हस्तान्यनेकरूपाणि तथाभेद्यं जतं शनम् अम्लानपङ्कजां मालां शिरस्य रचिजापराम् तदावशून्यं सुरयापानपात्रं धनाधिपः शेषस्य सर्वनागेशो महामणिविभूषितम् सम्मानिताननादोटे साटः सर्मुहुर्मुः तस्यानादेन घोरेण कुच्छ्रमा पूरितन्नभः चिचालवचनाजेन सकलास्तवहीधराः जये च देवाश्च बुधाताभूतिः सिंहवाहिनी सन्नद्धा किल सैन्यास्ते समुत्तस्थिरदायुधाः आक्रिमेति क्रोधादाभाश्च महिषासुरः राधाक्राञ्चानदभवं किरीटो लिखिताम्बरां शोभिताशेषपातालां धनुर्जानि स्वरेण ताम् शस्त्रास्त्रैर्बहुधा भक्तैरादीपतिगन्धरं महिषासुरसेनानीश्चिक्षराक्षो महासुरः अयुध्यतायुतानां च सहस्रेण महाहनुः पञ्चाशद्भ्यस्त्रिरसलो मा महासुरः ऋतोरथानां गोट्यातयुद्धे तस्मिन्न युध्यता बिडालाक्षो युतानां च पञ्चाशद्भिरथायुधैः युयुधस्संजगे देव्या सह तत्र महासुराः कोटिगोचरहस्रेण दधानां दन्तिनां तथा युयुधस्संजगे देव्या खड्गे परशभट्टिशैः केचिच्च जक्षवशक्तिः केचित् पाशां बराबरे लीलयेव प्रजिच्छेदशस्रास्तवर्षिणी अनाजस्थानना देवी स्तूयमाना सुदर्शिभिः चिचारासुरसैन्येषु वनेष्व बहुताशनः विश्वासामवदेयाश्च युध्यमाना रणेऽम्बिका नाशयन्तो सुरगणां देवी शक्त्युपबृंहिताः हवादयन्तमनहान् गणाः शङ्खां तथा परे खड्गादिभिः सचितो निदकारमहासुरान् पातयामास दैवान्यान् घण्टास्वरविमोहितान् विपोदितानि पातेन गतया भुविशेरते वेमश्चक्रे च जुतलमृषलेन भृशंहता सेनानुकारणप्राणामृतस्थितार्दनाः केषाञ्चिक्बाहवश्चिन्नाश्चिन्नग्रीवास्तदा परे एकवाक्कक्षशरणात् केचिद्देव्याद्युधा कृताः छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः कबन्धाश्चन्न शिरसः खड्गजिक्तिष्ठपाणयः तिष्ठ तिष्ठेति भाषन्तो देवी मन्ये महासुराः शौलितोघा महानद्यस्तद्यस्तस्रुप्रसस्रुवुः मध्ये साधुरसैन्यस्य वारणासुरवाजिनाम् सतसिंहो महानाजमुत्सृतं धृतकेतरः शरीरेभ्यो मरारीणामसूनिव विजन्वति
ఒక్కసారి ఓం ఋషిరువాచ సదేవీం శరవర్షేణ వవర్షతమనేద్రః యథా మేరుగిరే శృంగం తోయవర్షేణ తోయదః చిచ్ఛేదత సత్యోధజంజాతముచ్ఛదం దివ్యాజైవ గాత్రే జన్నతన్మానమాశకైః సింహమాహత్య ఖడ్గేన తీక్షధారేణ మూర్ధని ఆజగామభుజే సబ్జే దేవీమప్యత వేగవాన్ హలో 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 చిక్షేపదస్తు భద్రకాళ్యా మహాసురః దాజ్జల్యమానం తేజో విభవం వివాపరాద్ హదే తస్మిన్ వైజస్య జమోపదో ఆజగామగజారూఢస్థామతజుషదార్దనః భక్తాం శక్తిర్నిపతితాం దుష్వాక్రోధ సమన్వితః చిక్షేవ జామరశోలంబానే సతవిదాచ్ఛనతో యుధ్యమానో తదోస్తస్మాన్నాగాన్మహీగతో యుధాదేతి సంరబ్ధో ప్రహారే రతదారుణైః ఉదగ్రశరణే దేవ్యాః శిలావృక్షాదివిర్హతః దంతముష్యతలైశ్చైవ కరాలశ్చ నిపాతితః ఉగ్రాస్య ఉగ్రవీర్యం చ తదైవ చ మహాహను త్రినేత్రాజిత్రశూలేన జఘార పరమేశ్వరీ ఏవం సంక్షీయమానే తదైన్యే మహిషాసురః మాజిషేణ స్వరూపేణ త్రాసయామాస తాన్ గణాన్ వేగేన కాశ్చితపదాన్నాదేన భ్రమణేన చ విశ్వాసపవనేనాన్యాన్ పాతయామాస భూతలే सोभिगोपार्महावीरक्षुरक्षुण्णमहीतलः शृङ्गाभ्यां पर्वतान्नित्याञ्चिक्षेप जननादजा धृतशृङ्गविभन्नाश्च खण्डखण्डं ययुर्घटाः श्वासालिलास्ताशिततो न वेतन्नमसो जला साक्षात्पातस्य वैपाशं दम्बबन्धं महासरं तत्याज्यमाजिषं रूपं सोऽपिबद्धो महामृदे ततजैवाशपुरुषं जैवे चिच्छेदसायकैः तङ्खट्कजन्मना साद्धं ततः स्वधूर्महागजः ततो महासुरो भोजो माजिषं बपुरा स्थितः तदेव क्षोभज त्रैलोक्यं सचराचरं नरज्जजाजरस्वोऽप्यबलवीर्यपदोद्धतः विशालाभ्यां निक्षेप चण्डिकां प्रतिभूधरान् देव्युवाच ऋषिरुवाच ततस्वपदाक्रान्तस्थजार्दमुखात् तथा अर्धनिष्कान्त एवासीत् देव्या वीर्येण संवृतः ततो हाहाकृतं सर्वं दैत्यसैन्यं ननाशततो प्रशञ्जबलजग्वः सकला देवतागणाः టీ వచ్చింది తాగుతాను వాడు शक्रादयस्वरगणानि हतेति वीर्ये तस्मिन्दुरात्मनि सुराजिबले च देव्या देव्या जयातमिदं जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या तामं ज्ञामखिलदेशदेशदिवपूज्यां भक्त्या रतास्मि विदधातु शुभानि साना या श्री स्वयं सुकृतरां भुवनेश्वलक्ष्मीः पापात्मनां कृतजां हृदयेषु बुद्धिः श्रद्धा सजाङ्कुलधनप्रभवस्य लज्जातान्तानतास्त्वपरिपालय देवि विश्वम् हे
हेतुस्तवश्च जगदां त्रिगुणाभिदोषैरज्ञाजसय हरिहरादिभिरप्यपारा सर्वाश्रयामगलं जगदं शभूतमव्याकृताय परमा प्रकृतिस्वमाद्या या मुक्तिहेतुर्वजिञ्च महाव्रतात्मामभ्यस्य से सुनियतेन्द्रियतत्त्वसारैः मोक्षादिभिर्मुनिभितस्ततमस्तदोषैः विद्यासिता भगवती परमादिदेवी मेधासि देवी विदता किल शास्त्रधारा दुर्गाचतुर्गभवनार्वदङ्गा श्रीः कैटवादहृदयकृतादिवादा गौरी त्वमेव शिशुमौलकृतप्रतिष्ठा अत्यद्भुतं प्रहुतमात्तरुषा तथा विवक्त्रं महिषासुरेण दृष्ट्वा तदेव कविडं मृगडीकलालमध्यच्छिशाङ्गतयत्समयन्न सद्यः प्राणान् ममोदमीशस्तदेव चित्तं गैत्येवते कुपितान्तकदर्शनेन देवी प्रसीद परमा भवति भवाय सज्जो विनाशयति को भवति कुलानि विज्ञातमेतदेकैतस्तवेदन्नीतं वलं सुविबलं मीशासुरस्य ते सम्पदादनपदेशतनादिदेशां तेषां दिशासुरतदीतुर्बन्धुवर्गः धन्यास्थजेव निपुरात्मदमुच्यदाता येषां सदा भजयता भवति प्रसन्ना धर्म्यानि देवी सकलानि सदैव कर्माणि यत्याद्रतप्रकृतं सुकृते करोति स्वर्गं प्रयाति ततो भवति प्रदाता लोकत्रयेव बलदा नृतेन दुर्गे स्मृता हरसवीतरसे चिदन्तो स्वस्थै स्मृता मदैवदेव शुभां ददासि दारिद्र्ये दुःखभयहारिणिकात्मजन्या सर्वोपकारकरणाचितताद्रचित्ता ये विर्हते जगद्वेदसकन्दते ते कुर्वन्त नाम नरकाय जराजपापं सङ्ग्रामवृत्तिकं यदिवं प्रयान्तमद्वेतनोन्मयिनान् विदं च देवी दृष्टेव किन्न भवरे प्रकरोति भस्मा लोकान् प्रयान्त्रिपवो हि शस्त्रवोता यद्धर्मविदोयदेश्वदिरे ददाद्वि खड्गप्रभारणविस्मरणे स्ततोऽग्रे शूलाग्रहानिर्वेण दुशोसुराणां यन्नागनाविलयुषमदिन्दखण्डयोज्ञानं तमविलोकेतां तदे ततो दुर्वर्तवृत्तशमनं तव देवि शीलं रूपं तदेतदविदुर्यमतल्यमन्यैः वीर्यञ्च हत्रवृतदेव पराक्रमाणां वैरिष्टप्रकृतैव दयात्मजेत्तौ केनोपमा भवतदेश्च पराक्रमस्य हर्यारिपुत्रा चित्ते कुर्वाणपदस्थिरदां चतुष्टा त्वय्येव देवव्रते भुवनत्रयेऽपि त्रैलोक्यमेकनरकं निपुनाशनेन त्रातुं त्वया सफलमूर्धनि देवि हत्वा नीतादिवगुणपुगणाभयमप्यवास्तवस्माकमन्नदसरारभवन्नमस्ते शूलेन पाजिनो देवि पाजिकट्येन जाम्बिके घण्टास्वरेण पाजिजावत्यानि स्वरेण जा प्राच्यां रक्षप्रतीच्यां जदण्डिके रक्षदक्षिणे ब्राह्मणेनात्मशूलस्य वत्तरस्यां तदेश्वरी सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यन्तघोराणि तैरक्षा स्वां सदा भवं खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करवल्लभसङ्गीनि तैरस्मान् रक्ष सर्वदा ऋषिरुवाच एवं स्तुदासने दिव्ये कुसमैर्नन्दनोद्भवैः तथा गन्धानिलेपनैः भक्त्या समस्त्रैः स्थिततैर्दिव्यैर्धूपैः सुपूजिता प्राह प्रसादसमुखे समस्तान् प्रणतान् सुरान् देव्युवाच प्रियतां दजता सर्वे यतस्पत्तोऽभिवाञ्छितं देवावूजुः भगवन्त्याकृतं सर्वं न किञ्चिदवशिष्यते यदयं निहतश्चत्तदस्माकं महिषासुरः यदि चापि तेजस्तजास्माकं संस्मृता संस्कृता तन्नो हिंसेदा परमावतः यज्ञपत्यस्तमेरोधिस्वांशोऽस्यत्यबलानने तस्य वित्तर्तविवेर्धनदारादिसम्पदां वृद्धये स्मत्प्रसन्नात्मं भवेता सर्वदाम्बिके ऋषिरुवाच इति प्रसादिता देवे जगतोत्थे तदात्मनः तथेत्युत्ता भद्रकाली बभूवां तर्हितां नृपा इत्येतत्कदम्भूमसम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी पुनश्च गौरी देहात् सा समुद्भूता यथा भवतो वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः रक्षणाय च लोकानां देवानामुपकारिणी तत्क्षणश्चमयाख्यातं यथावत् कथयामि ते हरिं वो मार्कण्डे पुराणे सावन्निके मन्वन्तरे देवी माहात्म्ये अस्य श्री सप्तशती उत्तमचरित्रस्य रुद्र ऋषिः अनुष्टुप् छन्दः श्री महासरस्वती देवता भ्रामरी बीजं भीमाशक्तिः सूर्यस्तत्त्वं सामवेदस्वरूपं श्री महासरस्वती प्रीत्यर्थे जपे विनियोगः ओं ध्यानं खण्डाशूलहरानि शङ्खमसले चक्रं धनुस्सायकं हस्ते गतदेङ्गनान्दविलसज्जीतां शतुल्यप्रभा
गौरी देहसमुद्भवां धृतगदामाधारभूतां पूर्वामत्र सरस्वती मनुपदे शुम्भादिदैत्यार्दिनी ॐ नमश्चण्डिकायै ॐ क्लीं ऋषिर्वाचा पुराशुम्भरशुम्भाभ्यामसुराभ्यां शचीपदये त्रैलोक्यं यज्ञभागाश्च वृतावनवलाश्रयात् तामेव सूर्यतां तद्वधिकारं तथैन्दवम् वरुणस्य तामेव वनिर्धिञ्जयकरं वन्दकर्मजा महासराभ्यां तां देवीं स्मरन्ति स्वापराजितां तजास्पाकं परो दत्तो यतावस्तुस्थिताखिलाः भवतां नाशयिष्यामि दक्षिणात् परमापदः इति कृत्वामजं देवा हिमवं दण्डकेश्वरं जग्वस्तत्ततो देवीं विष्णुवायां प्रतिष्ठुमुः देवावूचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियता प्रणदास्पदां रौद्रायै नमो नित्यायै गौर्यै धात्रे नमो नमः ज्योत्स्रायै चेन्द्ररूपिण्यै सुखायै सततं नमः कल्याण्यै प्रणदां वृद्धे सिद्धे कूर्मो नमो नमः नैऋत्ये भूभृतां लक्ष्मी शर्वाण्यै ते नमो नमः दुर्गायै दुर्गपालायै सारायै सर्वकारिण्यै ख्यात्यै तदेव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै मृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिदा नमस्तस्यै नमः या देवी सर्वभूतेषु चेतने नमस्तस्यै नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिदा नमस्तस्यै नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु तृष्टारूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु तृष्टारूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु तृष्टारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता
या देवी सर्वभूतेषु कान्तिरूपेण नमस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण नमस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण नमस्थिता सर्वभूतेषु लक्ष्मीरूपेण नमस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण नमस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु वृत्तिरूपेण नमस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु वृत्तिरूपेण नमस्थिता या देवी सर्वभूतेषु स्मृतिरूपेण नमस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु स्मृतिरूपेण नमस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु स्मृतिरूपेण नमस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु दयारूपेण नमस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु दयारूपेण नमस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु दयारूपेण नमस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण नमस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु तुष्टिरूपेण नमस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु तुष्टिरूपेण नमस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु मातृरूपेण नमस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु मातृरूपेण नमस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु मातृरूपेण नमस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण नमस्थिता नमस्तस्यै नमः नमस्तस्यै नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण नमस्थिता नमस्तस्यै नमो नमः इन्द्रियाणामधिष्ठात्रे भूतानां चाखिलेषु च भूतेषु तन्तस्यै व्याप्त्यै देव्यै नमो नमः चितिरूपेण याकृत्समेतव्याप्त्यस्थिता जगतो नमस्तस्यै नमः चितिरूपेण याकृत्समेतव्याप्त्यस्थिता जगतो नमस्तस्यै नमः चितिरूपेण याकृत्समेतव्याप्त्यस्थिता जगतो नमस्तस्यै नमो नमः स्तुतासुरे पूर्वमभीष्टसंशया तथा सुरेन्द्रेण करोतु सा न शुभहेतरीश्वरे शुभानि हत्राण्यवहन्तु चापतः या साम्प्रतं चोद्धदैत्यताभिदेनश्वाभिरीजा च सुरैर्नमस्यते या च स्मृता तक्षणमेव हन्ति नः सर्वापदो भक्तिविरन्नमूर्तिभिः सुशिरुवाच एवं स्तवादयुक्तानां देवानां तत्र पार्वती सातवभ्याजयोनो ये जाक्रव्यादवनन्दना सा प्रवीतां सरादद्भवद्भिस्तूयते त्रगा शरीरकोशदत्तास्या समद्भूता द्रवीच्यवा स्तोत्रं ममेदित्क्रियते शुम्भदैत्य निराकृतैः देवैः समेते समरेण शुम्भे च पराजितैः शरीरकोशा दत्तास्या पार्वत्यानुस्यताम्बिका ततो लोकेषु गीयते तस्यां विरर्यतायां पुष्टाभूत्सापि पार्वती कालिके च समाख्याता हिमाचलकृताश्रया ततोऽम्बिकाम्बरं रूपं बिभ्राणां सुमनोहरं ददर्श चण्डो मुण्डस्य मृत्यो शुम्भनिशुम्भयोः ताभ्यां शुम्भाय जाख्याता सा देव सुमनोहरा काव्यास्ते स्त्रीमहाराजवादयन्ति हिमाचलं नैव तादृग्वचिद्रूपं दृष्टङ्गेन चिदुत्तमं ध्यायताङ्गाप्यसौ देवी कुह्यताञ्जासरेश्वरा श्रीरत्नमतिचार्वङ्गी द्योतयन्ती दिशस्विजा साधतिष्ठन्नदैत्येन्द्रतां भवान् द्रष्टुमर्हति यानि दत्तानि मनजो गजाश्वादीन वै प्रभो त्रैलोक्येन तमस्तानि साम्प्रतं तानि ते गृहे हैरावतस्थवानि जोगतिरत्नं वरं ददातु पारिजाततुष्टायां तथैवोच्चैः श्रवाहयः विमानमंसतं दग्धं मे तत्तिष्ठति तेऽङ्गणे रत्नभूतविहानीतं यदासीद्वे ततो भृतं नितिरेशमहाभक्तस्तवानीतो धनेश्वरात् किञ्जल्केणीञ्जरोचाभिर्मालामम्राजमङ्गजा छत्रं देवारणङ्ग्रेः काञ्जलस्रावितिष्ठति यदायं स्कन्दन्वनो यः पुरासीत् प्रजापतेः मृत्योरुत्क्रान्तिदानामशक्तिरीशद्वया वृता भाषस्सलिलराज्यस्य वातस्य भवजिग्रहे जवासदे देवदैत्यैर्रत्नान् समस्तान्यावृतादिते श्रीरत्नवेषा कल्याणी त्वया कस्मान्न गुह्यते ऋषिरुवाच दशम्येन वरश्वं सददा चण्डमण्डयोः प्रेषयामादनुग्रीवं दूतं देव्या महासुरः
इति चेत् वक्तव्या सा गत्वा वचनान् मम तथा चाप्येत सम्प्रीत्या तथा कार्यं तया लगो स तत्र गत्वा यत्रास्ते शैलोद्देशे तु शोभरे ताञ्च देवीं च नप्राः श्रक्षरं मधुरया गिरा दूतो उवाच देवी दैत्येश्वरस्तं भत्रैलोक्ये परमेश्वरः दूतोऽहं प्रेषितत्सेन तत्सकाशमिह गतः हव्याहताज्ञ सर्वासु यस्तदा देवयोनिषु नित्यता किल दैत्यादिसनदाः शुनश्व ततो मम त्रैलोक्यमखिलं मम देवावशानुगाः यज्ञभागानहं सर्वानुपाष्टामि पृथक् पृथगो त्रैलोक्येवल रत्नानि मम स्यान्यशेषतः ऋतं देवेन्द्रवाहनौ क्षीरोदमदनोद्भूतवश्यरत्तं ममामरेः उच्चैश्रवदज्ञं दण्डनिवृत्य समर्पितं यानि यान्यानि देहेषु गन्धर्वेषु उदकेषु च रत्नभूतानि भूतानि ताजमयि श्रीरत्नभूतान् तान् देवी लोके मन्यामहे वयं मां वापमानजं व्यापनिशम्भवरविक्रमं भजत्तं चञ्चलापाङ्गिरत्नभूताजमय्यतः परमैश्वर्यमुदलं प्राप्स्यते मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहतां वजा ऋषिरुवाच इत्युक्ता सा तदा देवी गम्भीरां तस्पिता जगौ दुर्गा भगवती भद्राजयेतुं धार्यते जगतो देव्युवाच सत्यमत्यं त्वया नात्रमिच्छा किञ्चित् त्वयोजितौ त्रैलोक्यादिपतिशुम्भोरुशम्भस्यातितातुषा किं तत्र विज्ञातं मिथ्या तत्क्रियते कथं श्रूयतामल्पबुद्धिता प्रतिज्ञाया कृता पुरा यो माञ्जयति सङ्ग्रामे यो मे तर्पं व्यपोहति यो मे प्रथमतो लोके समे भर्ता भविष्यति तदा गच्छति कुम्भोऽशुम्भो वा महासुरः भाञ्जित्वा किं तृणेनात्र पाणिं गृह्णातु मे लघु दूतौ उवाच अवलिप्तातमैवत्वं देवी ब्रूहि ममाकृतः त्रैलोक्ये पक्वमां तिष्ठेदग्रे शुम्भनिशुम्भयोः अन्येषामपदैत्यानां सर्वे देवानवैयुधि तिष्ठन्मुखे देवी किम्मनस्ते प्रमेकिका इन्द्राद्याः सकला देवाः तत्सर्येषां संयुधे शुम्भादीनां कथं तेषां स्त्रीप्रिया श्रितन्मुखं सात्वं गच्छमयेवोक्ता पार्श्वं शुम्भनिशुम्भयोः केशाकर्षनिर्धूतगौरवामागमिष्यति देव्युवाच एवमेतद्बली शुम्भोनुशम्भस्यात् वीर्यवान् किङ्करो प्रतिज्ञामयेतनालोचिता पुरा सत्वं गच्छमयोक्तं देयिते तत्सर्वमातृतः तथा विश्वासवेन्द्रं करोदयतो सावन्तिके मन्वन्तरे देवी महात्म्ये पञ्चमः जगदम्बार्पणमस्तु ओं नमश्चण्डिकायै ओं ऋषिरुवाच इत्याकर्णवशो देव्या सदूतो मर्षपूरितः समाजश्रमागम्य दैत्यराजादिविस्तरात् तस्य दूतस्य तद्वाक्यमागम्या श्रदात्ततः सक्रोधप्राह दैत्यानामधिपं धूम्रलोचनः ये धूम्रलोचनः सत्यं सदैन्यपरिवारितः तामालय बलां दुष्टाङ्गेशाग्रशरविक्कलाम् यदि वस्तिष्ठते वरः सहन्तव्यो वरोपयक्षोकं धर्मजे भव ऋषिरुवाच तेनाज्ञाप्यतशीघ्रं सदैत्यो धूम्रलोचनः व्रजश्चादहस्रानामसराणां धृतं ययो दृष्ट्वा तां ततो देवीं तुहिनाजलतं स्थितां जगादोचे प्रयाहीति मूलं शुम्भनिशुम्भयोः न चेत् प्रीत्यात् भवति मद्भर्तारमपैष्यति ततो बलानयामेषाङ्गेशाग्रशर्विक्कलां दैत्येश्वरप्रेतो बलवान् बलसंवृतः बलामयि समामे मन्ततः किन्दे करोम्यहं ऋषिरुवाच युक्तित्तस्वभ्यतावत्तामसरो धूम्रलोचनः हुङ्कारेण दम्भस्मा सा चकाराम्बिका ततः अतः क्रुद्धं महासैन्यवसराणां तदाम्बिका भवर्षदायके स्त्रीक्षे सदा शक्तिपरश्वदैः ततो ततुः कोपात् कृत्वा नादं सुभैरवं पपातासुरसेनायां सिंहो देव्या सवाहनः काश्चित् करप्रहारेण दैत्यानान्येन चापरान् आक्रान्त्यतादरेणान्यान् महासुरान् केशाञ्चित्पादयामातनकैः कोष्ठानि केसरी तथा तलप्रहारेण शिराञ्च कृतवान् पृथगो विच्छिन्नबाहुजलतकृतास्तेन स्तुतापरे धृतकेसरः क्षरेण तत्तलं सर्वं क्षयन्नीतं महात्मना तेन केसरिणा देव्या वाहनेनाधिकोपिना स्तुत्वा समद्रं देव्यार्हं तं धूम्रलोचनं वरं च क्षयेदं कृत्सं देवी केसरिणा तवा चुकोपदैत्यादिपुरुषन् प्रस्फुरिताधरः आज्ञापयामास चतो चण्डमण्डो महासुरौ हे चण्ड हे पुण्डबलेर्बहुले परिवारितौ तत्र गच्छत गत्यादा सामानीयतान् लघो एषेषा कृष्णबद्धाय दिवः संशयोजिते तथा देशाजले सर्वे ऋतरेर्विनिहन्यता तस्यां हतायां निष्ठायां निन्येत विनिवाजिते शीघ्रमागम्यतां बद्धा गृहीत्वा तामदाम्बिका मार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये षष्ठः जगदम्बार्पणमस्तु ओं नमश्चिण्डिकायै ओं ऋषिरुवाच आज्ञप्त्यास्ते ततो दैत्याश्चण्डमण्डपुरोगमाः चतुरङ्गलोयेभिर्यदायुधाः चतुर्शस्ते ततो देवी निषद्धास्यां व्यवस्थितां सिंहस्योपरशैलेन शृङ्गे महतिकाञ्जने ते दुष्पाता समादातिमत्यवं चक्रोदुद्यताः आकृष्टचापासुरा तथान्ये तत्समीपकाः ततः कोपचकारो चेदम्बिका तानलीन्मृति
कोपेन दास्यामशनमशीवन्नमभूत्तदा भुविकुटिकुटिलास्तस्याललालफलकातृतौ कालीकरालवदनाविष्क्रान्तादिभाषिणी नरमालाविभूषण दीपिचर्मपरिधाना शुष्कमां सातभैरव अतिविस्तारवदना दिक्पालनलभीषण निमग्नारक्तनयना नादापूरितदिन्मुखा सा वेगेनाभिभजिता घातयन्ती महासरान् सैन्ये तत्त्वसुरारी नाममक्षयित तत्फलं पार्शिग्राहकुजग्राहकीयतकण्ठा समन्वितान् समादायक हस्तेन मुखे जिक्षेपवारणान् तदेव योद्धं दुर्गे रथं सारथनाथः निक्षिप्तवक्त्रे दशनं चर्वयन्त्येत भैरवं एकञ्जग्राहकेशे गिरिवायामदजाबलं पादेन कन्यदेवान्यमरसान्यमपोदयतो तैर्मुक्तानि चतस्राणि महास्त्राणि तदासरेः मुखेन जग्रारुषारुजराणि तदान्यपि बलिनां तद्दनं सर्वमसराणां मरात्मनां ममर्दा भक्षयश्चान्यानन्याञ्चादालयत्तदा हसिनान यथा केचित् तत्ताङ्गताडिताः जग्वर्विराशमसुरातङ्काव्यहतास्तदा शरीर तत्फलं सर्वमसराणां निपातितं तुष्टाचण्डोऽपि तत्रावताङ्काले मतिभीषणा शरवर्षेर्महाभीमे भीमाक्षीता महासुरः छादयामादिचक्रेश्चमुण्डः क्षिप्रैः सहस्रतः तानि चक्राण्यनेकानि विषमानानि तन्मुखं बभुर्यतार्कबिम्बानि समूहो निघनोदरं ततो जहासादृशाभीरं भैरवनादिनी कालीकरालवक्त्राङ्गदुर्दर्शनोज्ज्वला उत्थायितमहासिंहं देवी चण्डमदावता गृहीत्वा जातकेयजतश्चेनादिदाच्छनतो हतमण्डोऽभ्यधावत्वं दुष्टाचण्डन्निपातितौ सागट्काभिहतं वृषा हतशेषं ततस्सैन्यं दुष्टाचण्डन्निपातितौ मुण्डं च समहावीर्यं दिशो भेजे भजातरौ शिरश्चण्डश्च काले च गृहीत्वा मुण्डमेव प्राह प्रचण्डाट्टासहस्रमभ्येति चण्डिकां भया तवात्रो बहुतौ चण्डमण्डो महापुषो युद्धयज्ञे स्वयं शुम्भनिशुम्भं च हनिष्यति ऋषिरुवाच तावानीतो ततो दुष्टा चण्डमण्डो महासरो उवाच कालीं कल्याणि लीलितं चण्डिकां वचः यस्माच्छण्डं च मुण्डं च गृहीत्वादमुपागता चामुण्डे च ततो लोके ख्याता देवी भविष्यति जय जय श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये सप्तमः जगदम्बार्पणमस्तु ओं नमश्चण्डिकायै ओं ऋषिरुवाच चण्डे जनहते बहुले च सैन्ये च क्षयते सुरेश्वरः ततः कोपपराधीनाचेता शुम्भप्रतापवान् उद्योगं सर्वसैन्यानाम् अद्य सर्वबलेत्याशरशीधृतायुधाः कम्बोनां च दर्शेर्यं निर्यातुस्वबलेर्वृताः कोटिवीर्यान् पञ्चादशराणां कुलानि वै शतङ्कुलानि धूम्राणां निर्गच्छन्तु ममाज्ञया कालकालावृता मौर्या कालिकेयास्तदासराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम इत्याज्ञाप्यासरपतिः शुम्भो वैरविशासनः निर्जगामहासैन्यसहस्रे बहुर्वेर्वृतः आयान्तं चण्डिकादुष्टा तत्सैन्यमतभीषणौ चास्तरे पूरयामास ततमेकगणान्तरौ ततः सिंहो महानादमतीव कुटुवा नृपा घण्टाश्रेण तन्नादानम्बिकाशोपब्रह्मयतो धनुर्जासिंहघण्टानानादापूर्वमुखाः निनादेभ्येषणे काले दिग्गे विस्तारितानुना तन्निनादमवश्यत्तदैत्यसैन्यैश्चतुर्दिशौ देवी सम्मस्तदा काली सरोषे परिवारिताः विनाशाय सुरद्विषां भवायामनसिंहानामतवीर्यबलान्विताः ब्रह्मेशुकः विष्णूनां तदेन्द्रस्य चैत्ययः शरीरेभ्यो निष्क्रम्य दुर्वये चिण्डिकाङ्गिजो यश्च देवस्य यत्रोपं यथाभूषणवाहनौ तद्देव दत्तचलुसरायोद्धमालयो हंसयुक्तविमानाग्ने साक्षतोत्रकमण्डलो आजाता ब्रह्मणशक्तिर्ब्रह्माणि सा विधीयते माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहिमलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धमभ्याजो दैत्यानम्बिका गुहरूपिणी तथैव वैष्णवी शक्तिर्गरुडवरदमुस्थिता शङ्खचक्रगदाशाङ्खकटकहस्ताप्युपाजयो यज्ञवाराहवतरं रूपं व्याबिभ्रतो हरेः शक्तिस्साप्याजयो तत्र वाराहीं बिभ्रतीं तनो नारसिंहेन धम्मश्च बिभ्रते सदृशं वपुः प्राप्त्या तत्र तदाक्षेपक्षिप्तनक्षत्रसम्मतिः वज्रहस्ता तथैवेन्द्रियगजराजोपरिस्थिता प्राप्त्या दास्मयेना तथा शक्तिस्तथैव ततः पर्वतस्ताभिरीशानो देवशक्तिभिः हन्यन्तामशा शीघ्रमम प्रीत्याः चण्डिका ततो देवी शरीरात्मिष्क्रान्तादिभीषणा चण्डिका शक्तिरत्विग्राशवाशिलजनादिनी सा चाह धूम्रजलमीशानमपराजिता दोतत्वङ्गच्च भगवन्वाश्रमशुम्भयोः दानवावधिगर्वितो ये चान्येतानवास्यत्वयुद्धाय समवस्थिताः त्रैलोक्यमिन्द्रोलभदान्येवास्सन्ताविर्मितः यूयं प्रयातवातारं यदि देवतमिच्छदा बलावदे पादततो भगवन्तो युद्धकाङ्क्षिणः तदा गच्छदप्यन्तमच्छिवाप्यशितेन वः ततो नियुक्तो दैत्येन तया देव्या शिवस्तजो शिवदूतेत लोकेऽस्मिन्नतः साक्षादिमागता तेऽपि श्रुत्वावतो देव्या शर्वाख्यातं महासुराः अमर्षापूरिता जग्मन्यतः कात्याजने स्थिता ततः प्रथमव्याघ्रे शक्तिदत्युष्टिवृष्टिभिः पवनशरद्धस्तामर्षास्तां देवी ममनारयः साचिदान् पयितान् बाणासोलनित्यपरश्वरान् चिच्छेदलीलयाध्यात्मादनमुक्ते महेशुभिः तस्यागतस्तदा काली दूलवातविदारितान्
खट्टाङ्गबोधतांश्चार्यं कुर्वन्ति विजरत्तदा कमण्डलजलाक्षेपहवीर्यनोदोजतः